सर्वेभ्यो नमो नमः। मम नाम नमो नमः। पुरुषोत्तम मोड़। अहम मंदसौर जनपदस्य मल्लारगढ़ विकासखण्डस्य बूडा ग्रामे निवसामि। मालवा प्रान्तस्य आवासीय कक्षायां समापन समारोहे भवतां सर्वेषां हार्दः स्वागतम्। कार्यक्रमः प्रारम्भः सरस्वती वन्दनात् कुर्मः। सरस्वती वन्दनार्थं टीना भगिनीं निवेदयामि यत् भवती आगच्छेत् तथा च सरस्वती वन्दनां कुर्यात्। भगिनी। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शंकर प्रभृतिभिः देवी सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्म विचार सार परमा आद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीम् अभयदां जाड्यामन्धकारव्यापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थिता वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदाम्। सरस्वती नमो नमः। धन्यवादः भगिनी। नमः। इदानीं ध्येयमन्त्रं भविष्यति। ध्येयमन्त्रार्थं लीना परुलेकर भगिनीम् आमन्त्रयामि। आगत्य ध्येयमन्त्रं वदेयुः। धन्यवाद पुरुषोत्तम महोदय। नमो नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। धन्यवादः भगिनी। अस्माकं सम्पूर्ण जीवन संस्कृतस्य कृते भवेत् इति ध्येयमन्त्रम् अस्मान् बोधयति। अस्माकं सौभाग्यम् अस्ति अस्माकं मध्ये अस्माकं कार्यक्रमे अतिथयः उपस्थिताः सन्ति। तेषां स्वागतम्। अतिथानां परिचयार्थम् अहं कृष्णा गाला भगिनीं निवेदयामि यत् ताः अतिथानां परिचयं कारयेत्। कृष्णा भगिनी। सर्वेभ्यः नमो नमः। अहं कृष्णा गाला सर्वेषाम् अतिथीनां परिचयं कारयामि। अस्माकं मध्ये उपस्थितः डॉक्टर रैलाश सेनानी अस्ति। महोदयः तेन्ध्वानगरस्य अतीव लोकप्रियः व्यक्तित्वः, चिकित्सकः, राजनीतिज्ञः, समाजसेवकः च अस्ति। अधुना महोदयः भाजपा अनुसूचित जनजाति मोर्चाः वडवानी जनपद अध्यक्षः अस्ति। महोदयः अति उत्कृष्टः समाजसेवकः, संस्कृत अनुरागिणी च अस्ति। वयं सर्वे गौरवम् अनुभवामः यत् अद्य महोदयस्य मार्गदर्शनम् अद्य प्राप्स्यामः। श्री सेनानी महोदयस्य कार्यक्रमे स्वागतम्।
इतोऽपि कार्यक्रमे आगतवान् मुख्य वक्ता रूपेण श्री प्रमोद पंडितः महोदयः। महोदयः संस्कृत भारत्याः मध्य क्षेत्रस्य क्षेत्रीय संगठन मन्त्रिः अस्ति। महोदयः संस्कृत भारत्याः अतीव पुरातनः कार्यकर्ता अस्ति। महोदयः संस्कृतस्य कृते समर्पित भावेन अहर्निशं कार्यं करोति। अद्य वयं महोदयस्य मार्गदर्शनं प्राप्स्यामः। महोदयस्य अपि कार्यक्रमेण स्वागतम्। इतोऽपि कार्यक्रमे आगतानां सर्वेषां दर्शकानां संस्कृतानुरागिणाम् अपि स्वागतम् अपि स्वागतम्। धन्यवादः भगिनी। अतिथयानां मालवा प्रान्तः पक्षतः अहं स्वापि स्वागतं करोमि। इदानीं संस्कृतभाषायाः प्रचारार्थं संस्कृतभारतीः अहर्निशं कार्यं करोति। संस्कृतभारत्याः परिचयार्थं रवीना भगिनीं निवेदयामि यत् संस्कृतभारत्याः परिचयं कारयेत्। रवीना भगिनी। हरि ओम् रवीना भगिनी। मम आम्। सर्वेभ्यः नमो नमः। मम नाम रवीना। अहं हरियाणा प्रदेशस्य हिसार नगरे परिवारेण सह निवसामि। अहं संस्कृतभारत्याः परिचयं करिष्यामि। संस्कृतभारत्याः संस्कृतस्य अध्ययनाय सम्भाषणकौशलं वर्धनाय च विभिन्न आयामाः सन्ति, यथा 10 दिवसीयः सम्भाषणशिबिरं, गीताशिक्षणकेन्द्रं, साप्ताहिक सम्मेलनं, बालकेन्द्रं, प्रचार माध्यमेन संस्कृत अध्ययनम् इत्यादि। लक्षः जनाः संस्कृतस्य प्रचाराय कार्यं कुर्वन्ति। संस्कृत भारती निष्ठावान् समर्पितवान् कार्यं कृतवान् संघटनं ये विना लाभ अपेक्षा समाजे सर्वत्र जाति धर्म वर्ग लिंग भेदानां परित्यज्य संस्कृत ज्ञानं प्रसारयन्ति। संस्कृत भारती संपूर्ण विश्वे संस्कृतस्य प्रसारं करोति। 81-9 तमे वर्षे श्री चम्मुकृष्ण शास्त्री वर्येण स्थापिता एषा संस्था अद्य देशे विदेशेषु अपि सम्यक् कार्यं करोति। भवन्तः अपि एतया संस्था सह भूत्वा कार्यं कुर्वन्ति इति प्रार्थना अस्ति। धन्यवादः सर्वेभ्यः। धन्यवादः भगिनी। संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन आत्मानम् आहुतं मन्ये इति निर्दृढ कृत्वा संकल्पं वयं संस्कृतभाषायाः प्रचारः करिष्यामः। इदानीं वृत्तवाचनं भविष्यति। वृत्तवाचनार्थम् अहं संजय सुल्तानिया महोदयं निवेदयामि यत् ते आगत्य वृत्तं वाचनं कुर्युः। संजय महोदय। नमो नमः सर्वेभ्यः। नमो नमः। अहं संजय सुल्तानिया झारखंड प्रदेशस्य रांची नगरे निवसामि। 2023 जुलै मासस्य 31 दिनाङ्कात् आरब्धस्य संस्कृत भारती सिन्धवा मालवा प्रान्तस्य मध्यप्रदेशेन सञ्चालितस्य ऑनलाइन शिबिरस्य अद्य समापन कार्यक्रमः प्रचलति। वर्षद्वयात् पूर्वम् अहं सामान्य छात्रत्वेन एतादृशे एकस्मिन् शिबिरे सम्मिलितः अभवम्। मैं थोड़ा हिंदी भी बोल देता हूँ। 2 वर्ष पहले मैंने इसी संस्कृत भारती के इसी शिविर में 2 वर्ष पहले मैं सम्मिलित हुआ और एक साधारण छात्र के रूप में मैं सम्मिलित हुआ और मेरी रुचि बढ़ती गई और मैं अब इस स्थिति में हूँ कि संस्कृत पढ़ा भी पाता हूँ। मम रुचि कारणात् अद्य अहं संस्कृतं पाठयितुं समर्थः अस्मि। यदि आप भी इस तरह निरंतर अभ्यास करेंगे
तो धारा प्रवाह संस्कृत बोल पाएंगे। यदि भवन्तः निरन्तरम् अभ्यासं कुर्वन्ति तर्हि कतिपयेषु दिनेषु प्रवाहपूर्ण संस्कृतं वक्तुम् अपि शक्नुतः। प्रधानमन्त्री नरेंद्र मोदी अपि उक्तवान् सः अतीव प्रसन्नः यत् जनानां मनसि संस्कृत विषये जागरूकता वर्धिता, तस्य प्रति गौरवस्य भावः अपि वर्धितः। संस्कृतं विश्वस्य प्राचीनतमा भाषा अस्ति। अनेकानाम् आधुनिकभाषाणां माता इति कथ्यते। संस्कृत प्राचीनतायाः कृते, वैज्ञानिकतायाः कृते, व्याकरणस्य कृते, अर्थात हिंदी में कहूँ तो पुरातन दृष्टि से देखें तो प्राचीनता की दृष्टि से, वैज्ञानिकता की दृष्टि से, व्याकरण की दृष्टि से, यहाँ तक कि वैज्ञानिक लोग भी इसे एक पूर्ण भाषा मानते हैं, जो सब तरह से उचित है। भारतस्य कियत् प्राचीनं ज्ञानं संस्कृत भाषायां वर्षसहस्राणि यावत् संरक्षितम् अस्ति। अगर हम भारत को, भारतीय संस्कृति को पूरा जानना चाहते हैं तो संस्कृत में ही हमें पूरा ये शास्त्र मिलते हैं। और अब मैं कहूंगा, सभी से अनुरोध करूंगा कि पुनः ये शिविर प्रारंभ हो रहा है 1 नवंबर से। तो नवंबर मासस्य प्रथम दिनात् पुनः शिविरस्य आरम्भः भवति। महोदय 6 नवंबर, 6 नवंबर। हाँ, प्रथम दिनात् पुनः शिविरस्य आरम्भः भविष्यति। भवन्तः सर्वेषां नूतनानां मित्राणां सहभागी भवन्तु। आप सभी अपने मित्रों के साथ पुनः 1 नवंबर से शिविर में सम्मिलित हों। धन्यवाद। धन्यवादः संजय महोदय। इदानीं समयः अस्ति अस्माकं ज्येष्ठः कार्यक्रमस्य मुख्यवक्ता श्री प्रमोद महोदय श्रोतुम्। शरीरः समर्पित, मनः समर्पित, एषः जीवनं च समर्पितः। एतादृश भावं मनसि निधाय जीवनं यापनं कुर्वन्ति श्री प्रमोद महोदय। अहं महोदयं निवेदयामि अस्मान् बोधयतु। श्री पंडित प्रमोद महोदय। नमस्ते सर्वेभ्यः। प्रप्रथमं तु विजयादशम्याः सर्वेभ्यः नैकाः शुभकामनाः। गत 10 दिनेभ्यः वयं मातुः आराधनां कृतवन्तः। मातुः आराधनायाः शक्त्याः प्राप्तशक्तेः समाजकार्याय सर्वे करिष्यन्ति इति मनसि निधाय पुनः सर्वेभ्यः विजयादशमी पर्वणः सर्वेभ्यः शुभकामनाः। अत्र तु मम शिक्षिका अपि उपविष्टा अस्ति, वन्दना नापडे भगिनी अस्ति। एषा प्राध्यापिका अस्ति, तां दृष्टवान् इदानीं। सा मम शिक्षिका, संस्कृतशिक्षिका अस्ति। उत्तमम्। इदानीं कश्चन संजय महोदयेन उक्तं जुलै मासस्य 31 दिनाङ्कतः इदं शिबिरम् आरब्धमस्ति। अद्य समापनकार्यक्रमः इति। तेनैव तत्र भाषणे उक्तं धाराप्रवाहेण संस्कृतं वक्तुं वयं समर्थाः भवामः इति। परन्तु मम चिन्तनम् इतोपि किञ्चित् भवन्तः तथा न स्वीकुर्वन्तु। मम आग्रहः अस्ति, इदानीमपि अस्माकं भाषणे, अस्माकं संस्कृतभाषा सम्भाषणे मध्ये मध्ये वयम् अन्य भाषा प्रयोगं कुर्मः। तर्हि इदं समापनम् अथवा अयम् आरम्भः 90 दिनानि यावत् भवन्तः संस्कृतम् अत्यन्तं सरलं, संस्कृतभाषा नैव कठिना न च क्लिष्टा न च कठिना इति ज्ञातवन्तः। संस्कृतं कठिनं नास्ति। मम नाम भवत्याः नाम तावदेव संस्कृतं नास्ति। संस्कृतम् इतोपि अग्रे अस्ति।
यथा वयं माता अस्मान् साक्षात् प्रथमदिने एव भवान् पंचमी कक्षायां गत्वा उपविशतु इति न वदति खलु। प्रथमदिने सा पूर्वार्ध अनन्तरम् उत्तरार्ध अनन्तरं प्रथमकक्षायाः प्रवेशः, द्वितीयकक्षायाः प्रवेशः, तृतीयकक्षायाः प्रवेशः, क्षणे क्षणे वयं सरलतः प्रौढत्वं प्रति गच्छामः। तथा संस्कृतभाषायामपि अस्ति। संस्कृतभारती सरलमानकाधारेण संस्कृतम् अत्यन्तं सरलम् इति मनसि जनानां प्रेरणां दत्वा जनेभ्यः संस्कृतम् इतोपि अग्रे पठन्तु इति प्रेरणां ददाति एतादृश शिबिरमाध्यमेन। परन्तु अत्रैव इतिश्री नास्ति, इतोपि बहु किमपि अस्ति। सागरः भवति खलु, सागरः, तडागः, तडागः लघु भवति, सागरः तु विशाल भवति। सागरे तु अथाह जलम् अस्ति। यावत् भवान् तत्र निमज्जनं कर्तुं शक्नोति, एकजन्मः तु न पर्याप्तम्, एकजन्मः तु न पर्याप्तम्, जन्म जन्मानि आवश्यकानि, तावत् साहित्यम् अस्ति। भारतीय वाङ्मयं तावदस्ति। तस्य अध्ययनं केवलम् अध्ययनं न, केवलम् अध्ययनं तु तोतापि रटनं करोति, परन्तु तोता रटनेन लाभः नास्ति। यद्मया पठितं, यद्मया ज्ञातं, तस्य अङ्गीकरणं, तस्य भावः मनसि आगच्छेत्। नो चेत् बहवः जनाः वदन्ति मम तु गीता कण्ठस्थ अस्ति। गीता यद्यपि कण्ठस्थ अस्ति, परन्तु गीता सदृशं जीवनम् अस्ति वा इति प्रश्नं करोति चेत् न, कठिनम् अस्ति। यद् मया पठितम्, अहं कस्मादपि पठितवान्, केनचित् मां सम्भाषणं पाठितम्, अग्रे इतोपि किमपि सः पाठयिष्यति, परन्तु तद् अहं पठितवान् इति कदा ज्ञातव्यम्? कश्चन अहं ज्ञातवान् इति कदा वदति इति एकः प्रश्नः अस्ति भवतां सर्वेषां पुरतः। उत्तरम् आगच्छति चेत् चेतन महोदयं सूचयन्तु अथवा अस्माकं कुसुम भगिनीं सूचयन्तु। उत्तरं यदि आगच्छति, कदा अहं पठितवान् इति कदा वक्तव्यम् इति अहं ताभ्यां सूचयिष्यामि। अहं पठितवान् इति कदा ज्ञातव्यम्? मन्दं मन्दं यद् अहं संस्कृतं पठन् अस्मि, तद संस्कृतम् इतोपि मया अग्रे गन्तव्यं, प्रौढत्वं प्राप्तव्यम्। प्रथमदिने शिशु भवति खलु, माता रोटिकाम् आनीय अथवा जलम् आनीय किं करोति? मम पिबतु, मम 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 मम। बालकः, शिशु किं पश्यति? माता ओष्ठमेलनं करोति, मम इति आगच्छति, तदा ध्वनि स शृणोति, श्रवणकर्मं करोति, नेत्रयोः पश्यति, मातुः ओष्ठद्वयं मेलनं भवति चेत् अम् अम् इति ध्वनि आगच्छति। तदा स चिन्तयति माता मम कृते मम इत्युक्ते जलं, मम इत्युक्ते जलं। मन्दं मन्दं पा इति रोटिकां, लघुवी रोटिकां स्वीकरोति अथवा किमपि खाद्य पदार्थं स्वीकरोति, पा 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 स्वीकरोतु, पा स्वीकरोतु। एषः पा इत्युक्ते रोटिका चिन्तयति, मम इत्युक्ते जलं चिन्तयति। परन्तु किं सत्यं? मम इति जलं वा, पा इति रोटिका भोजनं वा? न, तत्तु अस्माकम् आरम्भकालः। इदं यत् अस्माभिः किमपि पठितमस्ति सम्भाषणशिबिरमाध्यमेन, सः अस्माकं प्रारम्भिककालः, आरम्भकालः अस्ति। इतोपि अस्माभिः अग्रे गन्तव्यम्। अग्रे गन्तव्यं चेत् किम्? एकपदपुरस्सरः गन्तव्यम्। अग्रे अस्ति अस्माकं पत्राचारद्वारा संस्कृतम् इति पठनं शक्यते। पत्राचारद्वारा शिक्षणं, पत्राचारद्वारा शिक्षणं भारते 11 भाषासु अस्ति। आङ्ग्लभाषायाम् अस्ति, हिंदी भाषायाम् अस्ति, मराठी भाषायाम् अस्ति, तेलुगु अस्ति, गुजराती अस्ति। 11 भाषासु पत्राचार द्वारा शिक्षण इति योजना अस्ति।
आभासे ऑनलाइन माध्यमेन अन्तर्जाले भवान् सर्वं पूरयतु। पुस्तकं भवता गृहे आगच्छति, प्रश्नपत्रमपि आगच्छति, अनन्तरं पठतु सुखेन। द्विवर्षात्मकः सः पाठ्यक्रमः अस्ति। प्रवेशः, परिचयः, शिक्षा, कोविद इति पठित्वा मन्दं मन्दम् अग्रे गच्छतु। तेन अस्माकं भाषायां यदा वयं भाषणं कुर्मः तदा शुद्धता आगच्छति, प्रौढत्वम् आगच्छति। तेन व्याजेन अस्माकं या कापि मातृभाषा अस्ति सा मातृभाषा अपि सुदृढा भवति। तदर्थम् अद्य भवताम् इतोपि बहवः कार्यक्रमाः सन्ति। मम प्रातःकाले शीघ्रं यानम् अस्ति, मया गन्तव्यम् अस्ति। तदर्थम् अहं मया शीघ्रं बहूनि कार्याणि समापनीयानि सन्ति। तस्मात् अहं मम भाषणम् अस्ति चेत् शीघ्रतां करोतु इति निवेदनं कृतवान्। भवन्तः सर्वे अङ्गीकृतवन्तः, अवसरं दत्तवन्तः, माम् अत्र आहूतवन्तः, श्रुतवन्तः। परन्तु अत्रैव न स्थगनीयम्। इतोपि अग्रे संस्कृत अध्ययनं भवन्तः करिष्यन्ति चेत् अयं समापनः कार्यक्रमः नास्ति, अयं भवतां सर्वेषां संस्कृत प्रवेश कार्यक्रमः, संस्कृत प्रौढत्वं प्राप्तव्यम् इति कार्यक्रमः भवन्तः सर्वे चिन्तयन्तु। भवन्तः सर्वे धैर्येण श्रुतवन्तः, तदर्थं भवतां सर्वेषां स्वागतं। पुनः भवन्तः उत्तमाः कार्यक्रमाः अत्र कुर्वन्ति, नाटकानि अपि सम्यक् कुर्वन्ति। भवन्तः सर्वे अद्य सज्जा अपि सन्ति। उत्तमः कार्यक्रमः भवतां सर्वेषां भविष्यति। नाटकमपि उत्तमं भविष्यति। एनं नाटकम् एकवारं कुत्रचित् एकत्रिता मिलित्वा सर्वे भवन्तः तद् वीडियो चित्रपटनिर्माणं कुर्वन्तु, तेन इतोपि आनन्दः भविष्यति। कथं भविष्यन्ति भवताम् आयोजकाः सर्वे चिन्तयेयुः इति निवेद्य विरमामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः महोदय। धन्यवादः महोदयः। इदानीम् अस्माकं क्षेत्रस्य सांसद महोदय अपि मया सह एव आसीत्। इदानीं सः गतवान्। किन्तु सः अस्माकं कार्यक्रमं न दृष्टवान्। किञ्चित् सः शीघ्रतायाम् आसम्। मम इच्छा आसीत् सः अपि अस्माकं कार्यक्रमे आगच्छेत्, किन्तु सः कुत्रचित् आसीत्। धन्यवादः महोदय। अस्तु महोदय। आम्, धन्यवादः प्रमोद जी।